श्री गणेश शारदा गुरुभ्यो नमः। हरिः ओम। यत्राग्निस्ताप्यते तत्र श्वेततण्डुलचूर्णेन प्रादेशमात्रं चतुरस्रस्तण्डिलं कल्पयित्वा द्वाभ्यां दर्भाभ्यां तत्र प्राचीरुदक्षग्स्ताः उदीचिः प्राक्षग्स्ताः तिस्रस्तिस्रो रेखा लिखित्वा अद्भिरवोक्ष दर्भादिकं नैऋत्यां निरस्य अपौपस्पृश्य भूर्भुवस्वरोमित्यग्निं प्रतिष्ठाप्य भूर्भुवस्सुवरोम् अवोक्षणतोयशेषं प्रागुदग्वोच्छिच्य अन्यदुदकमानीय परिस्तरणाद् बहिः प्रागुदग्वाणि दध्यात् अज्ञानेन पात्रयो रक्षतोदकं निनीय अग्निविद्ध्वा चत्वारि शृङ्गात्रयो अस्य पादाद्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरोरवीति महो देवो मर्त्यागुम् आविवेश यज्ञेश्वरं ध्यायामि सप्तहस्तश्चतुःशृङ्गः सप्तजिह्वोद्शीर्षकः त्रिपात् प्रसन्नवदनः सुखाशीलशुचिस्मितः स्वाहान्तु दक्षिणे पार्श्वे देवीं वामे स्वदां तदा बिभ्रद्दक्षिणहस्तैस्तु शक्तिमन्नं सृजं श्रुवं तोमरं व्यजनं वामे घृतपात्रं तु धारयन् मेषारूढं जटाबद्धं गौरवर्णं महोजसं धूमध्वजं लोहिताक्षं सप्तार्चिः सर्वकामदम् आत्माभिमुखमासीनम् एवं ध्यायेत् उदासनम् एष हि देवः प्रतिशोढ सर्वाः पूर्वो हि जातस्य उगर्भे अन्तः स विजायमानस्य जनिष्यमानः प्रत्यन्मुखा आस्तिष्ठति विश्वतोमुखः हे अग्ने प्राङ्मुखो देव मम अभिमुखो भव सुमुखो भव सुप्रसन्नो भव वरदो भव यथोक्तजिह्वया हविर्गृहाण ओं भूर्भुवस्सुवः तच्छवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् इति सोदकेन पाणिना प्रदक्षिणमग्निं परिसमूह्य अग्निमलङ्कृत्य अग्नये नमः हुतवहाय नमः हुताशिने नमः कृष्णवर्त्मने नमः देवमुखाय नमः सप्तजिह्वाय नमः वैश्वानराय नमः जातवेदसे नमः दक्षिणोत्तरैः उत्तराधरैः प्रागुदग्रैः षोडशदर्भैः अग्निं प्रागादिप्रदक्षिणं पृथक् पृथक् परिस्तृणाति पुरस्तात् दक्षिणतः पश्चात् उत्तरतः उत्तरेणाग्निं प्रागग्रान् द्वादशदर्भान् सग्स्तीर्य द्वन्द्वं यञ्च पात्राणि प्रैणक्ति देवसंयुक्तानि गर्वाद्यस्ताल्यौ प्रोक्षणश्रुवाविधि समोसाग्रोदो दर्भौ प्रादेशमात्रो पवित्रे कुरुते तृणङ्काष्ठं वान्तर्धाय छिनत्ति ननखेन अप उपस्पृश्य मूलादारभ्याग्रादद्भिरनुमृज्य प्रोक्षणपात्रे निधाय प्रोक्ष्य अपरेणाग्निं पवित्रान्तर्हिते पात्रे अक्षतैः सह अप आनीय उत्तानहस्तयोरङ्गुष्ठोपकनिष्ठिकाभ्याम् उदगग्रे गृहीत्वा प्राचीस्त्रिरुत्पूय स पवित्रेण पाणिना पात्राणि संस्पृश्य उदक्प्रवणपात्राण्युत्तानानि कृत्वा पवित्रेण त्रिः प्रोक्ष्य प्रोक्षणतोयशेषं दक्षिणतो निधाय तत्पवित्रम् आज्यपात्रे निधाय आज्यस्थालीमादाय आज्यं विलाप्य अपरेणाग्निं पवित्रान्तर्हितायाम् आज्यस्थाल्यामाज्यं निरूप्य उदीचोऽङ्गारान् निरूह्य तेष्वाज्यमधिश्रित्य ज्वलता तृणेनाधोगामिन्या दीप्य आज्ये पटिबलीकृत्य द्वे दर्भाग्रे प्रच्छिद्य अपौपस्पृश्य प्रक्षाल्य प्रत्यस्य आज्ये प्रास्य त्रिपर्यग्निकृत्वा उदगुद्वास्य अङ्गारान् प्रत्यूह्य उदगग्राभ्यां पवित्राभ्यां पुनराहारमाद्यं त्रिरुत्पूय प्रागारभ्या पश्चान्नीत्वा पुनः प्रागेव समाप्तिः पवित्रग्रन्थिं विस्रस्य अपौपस्पृश्य प्रक्षाल्य प्रागग्रमग्नो पवित्रे अनुप्रहरति वामदक्षिणहस्ताभ्यां सृक्स्रुवावग्नो प्रतितप्य त्रिभिर्दर्भाग्रैः समृज्य पुनः प्रतितप्य प्रोक्ष्य आज्यपात्रस्योत्तरतो दक्षिणतो दर्वीमुत्तरतो इतरदर्वीं च निधाय दर्भानद्भिः सग्स्पृश्याग्नौ प्रहरति अदितेऽनुमन्यस्व अनुमतेऽनुमन्यस्व सरस्वतेऽनुमन्यस्व देवसवितः प्रसुव ततः यथोपदेशं प्रधानाहुतिर्हुत्वा पुनः परिशिच्य अदितेऽन्वमग्गुस्थाः अनुमतेऽन्वमग्गुस्थाः सरस्वतेऽन्वमग्गुस्थाः देवसवितः प्रासावीः।